मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। पुनरेकवारं भवतां समेषां पुरतः कारकप्रकरणं पाठयितुमहं समुपस्थितोऽस्मि। गतदिने अस्माभिः प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इत्यत्र प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे इति पदे कस्तावत् समासः कथञ्च विग्रहः इत्येतत् सर्वम् अधीतम्। तत्रापि प्रातिपदिकार्थस्य लिङ्गञ्च परिमाणञ्च वचनञ्चेति प्रातिपदिकार्थलिङ्गपरिमाणवचनानि एतावत्पर्यन्तं कः समासः इत्येतत् सर्वम् अधीतम्। अनन्तरं प्रातिपदिकार्थलिङ्गपरिमाणवचनानि एव इति विग्रहे मयूरव्यंजकादित्वात् अत्र समासः सच समासः तत्पुरुषसंज्ञकः इति अस्माभिः प्रतिपादितम्। समासविषये नैके पक्षाः भवद्भिः ज्ञाताः श्रुताश्च सन्ति। ते च पक्षाः प्रायेण भूषणसारे अन्यस्मिन् ग्रन्थे कौमुद्यां वा प्रतिपादिताः सन्ति। क्वचित् समासस्य चत्वारः भेदाः, क्वचित् पञ्चभेदाः। तत्र तत्र स्वस्वरीत्या व्याख्यानकर्त्रा समासभेदः प्रतिपादितः वर्तते। किन्तु अन्यः अपि प्रकारः समासभेदनिरूपणे वर्तते। समासः द्विविधः, नित्यः अनित्यश्च भवति। तत्र अनित्यः समासः प्रायेण वर्तते, यतोहि यथा सामासिकस्य पदस्य समस्तस्य पदस्य अर्थबोधनाय लोके अस्माभिः प्रयोगः क्रियते, तद्वत् व्यस्तस्य वाक्यस्यापि प्रयोगो भवति। यथा राजपुरुषः इति समस्तं पदं राज्ञः पुरुषः इति विग्रहवाक्यम्, इदमपि विग्रहवाक्यम् अस्माभिः प्रयुज्यते, यतोहि समासः विभाषा इत्यस्य अधिकारे प्रोक्तः वर्तते। अतः स समासः अनित्यः। यः समासः समस्तं पदमपि यत्र अस्माभिः प्रयुज्यते, वाक्यमपि अर्थबोधनाय प्रयुज्यते। किन्तु क्वचित् क्वचित् नित्यमित्यादि प्रयोगबलेन सामर्थ्याद् वा समासिकं पदमेव प्रयुज्यते, तस्य विग्रहवाक्यं लौकिकं विग्रहवाक्यं न भवति। अथवा क्वचित् क्वचित् लौकिकं विग्रहवाक्यं भवदपि यादृशानां पदानाम् अथवा यादृशयोः पदयोः समासः तादृशाभ्यां पदाभ्याम् अस्माभिः विग्रहवाक्यं न प्रदर्श्यते, स एव समासः नित्यसमासः। अतएव नित्यसमासस्य द्वैविध्यम्, अविग्रहः अस्वपदविग्रहश्च। अविग्रहः इत्यस्य अभिप्रायः वर्तते सर्वथा विग्रहः नास्तीति न। यदि विग्रहः एव नास्ति तर्हि समासः कथम्? अविग्रहः इत्यस्य अभिप्रायः नास्ति लौकिक विग्रहः यस्य तथाविधः समासः अविग्रहः इति उच्यते। यथा कृष्णसर्पः अथवा कस्यचित् नाम वर्तते, यथा मम नाम ब्रजभूषणः, शुद्धं तावत् भवति व्रजभूषणः, तत्र दन्तोष्ठ्यः। व्रजभूषण इति पदस्य लौकिकं विग्रहवाक्यं वक्तुं न शक्यते, यतोहि भूषयत् इति भूषणः
ब्रजस्य भूषणः इत्यादि रूपेण विग्रहवाक्यम् उच्यते चेत् तदा अस्य मांसपिण्डस्य बोधो न भवति, कृष्णस्य बोधो भवति। अतः यत्र कुत्रापि संज्ञा वर्तते संज्ञापदस्य लौकिकं विग्रहवाक्यं न भवति, अपितु समास प्रसाधनाय अलौकिक विग्रह मात्रमेव भवति। यथा कृष्णसर्पः, कृष्णश्चासौ सर्पः इति विग्रहः नास्ति, अपितु कृष्णसु सर्पसु इति अलौकिकं विग्रहवाक्यं कृत्वा समासः क्रियते। यतो हि समासस्य प्रवृत्तिः अलौकिके विग्रहवाक्ये न तु लौकिके। लौकिके विग्रहवाक्ये शास्त्रेण किमपि कर्तुमेव न शक्यते, यतः राज्ञः पुरुषः इत्यत्र उभयोः पदयोः सिद्धत्वात्। अतः प्रकृते इदम् आयातम् अविग्रहः नाम यस्य लौकिकं विग्रहवाक्यं नास्ति। तथाविधः समासः अविग्रहः नित्यसमासः। प्रकृते तु अस्वपद विग्रहः। अस्वपद विग्रह इत्यस्य अभिप्रायः अयं नित्यसमासः अस्य लौकिक विग्रहोऽपि वर्तते, अलौकिक विग्रहोऽपि वर्तते, किन्तु इयान् भेदः समस्ते पदे यत् यत् पदम् अस्माभिः दृश्यते विग्रहवाक्ये समेषां तेषां पदानां प्रयोगो न भवति। तादृशः एव समासः अस्वपद विग्रह समासः, अथवा एवमपि क्वचित् क्वचित् उच्यते नित्यसमासस्य अस्वपद विग्रहः। यथा एकम् उदाहरणं राजान्तरं, भाषान्तरं, ग्रामान्तरं। ग्रामान्तर समस्तं पदं वर्तते। अस्मिन् समस्ते पदे ग्राम शब्दः, अंतर शब्दः इमौ द्वौ शब्दौ दृश्येते, किन्तु यदा विग्रहवाक्यं भवति तदा अन्येन तत्समानार्थकेन पदेन क्रियते। यथा अन्यो ग्रामः ग्रामान्तरम्। तर्हि ग्रामान्तरे ग्रामान्तर इति पदे समस्ते पदे ययोः द्वयोः पदयोः प्रयोगः अस्ति। तयोः पदयोः सर्वथा लौकिके विग्रहवाक्ये प्रयोगो नास्ति कृत्वा अयमपि समासः नित्यसमासः। अस्वपद विग्रह इति शब्दस्यापि व्युत्पत्त्या तथाविधः एव अर्थः। नास्ति स्वपदेन विग्रह, अर्थात समास घटकी भूतेन पदेन लौकिकं विग्रहवाक्यं यदा न भवति तादृशं विग्रहवाक्यम् अस्वपद विग्रह इति पदेन उच्यते। प्रकृतसूत्रे तत्पुरुषः तु अस्त्येव, यतो हि तत्पुरुषस्य अधिकारे मयूरवंशकादयश्च इति सूत्रं पठितं वर्तते, किन्तु सहैव अयं समासः नित्यसमासः। यतः अत्र विग्रहवाक्यं भवति प्रातिपदिकार्थ लिंग परिमाण वचनानि एव। समस्तं पदं भवति प्रातिपदिकार्थ लिंग परिमाण वचन मात्रम्। पश्यतु, अत्र मात्र पदं समास भूते समस्ते पदे अस्माभिः दृश्यते, किन्तु विग्रहवाक्ये मात्र पदं नैव भवति, अपितु तत्समानार्थकेन एव पदेन विग्रहः अत्र सर्वैः प्रदर्श्यते। एतावता अयं तत्पुरुषः नित्यतत्पुरुषः नित्यसमासः इति उच्यते। अतएव कैश्चित् क्वचित् क्वचित् परम्परायाम् उच्यते अत्र एकं वार्तिकमस्ति, मात्रान्तरयोः नित्यसमासः क्लीवत्वञ्च।
किंतु वार्तिकमिदम् अस्माभिः कौमुद्याम् अन्यत्र वा नैव दृश्यते। किंतु चिंता न विधेया, न दृश्यते इति कृत्वा नास्तीति न। निपातनं नाम यथा कथंचित् तस्य रूपस्य सिद्धिर्भवेत् सा कल्पना अस्माभिः विधेया। अतः प्रकृत सूत्रेण निपातनात् समासः क्रियते। निपातनात् तादृशं वार्तिक वाक्यमस्तीति कल्पनापि कर्तुं शक्यते, किंतु मया यावद् अन्वेषणं कृतं परंपरायां केवलं श्रूयते ईदृशं वचनं नास्ति, आवश्यकतापि नास्ति। साक्षात् सूत्रेणैव समासः क्रियताम्। यद्यपि अन्यानि वार्तिक वचनानि अत्र सूत्रे वृत्तौ दृश्यन्ते, किंतु एवं भूतं वचनं कौमुद्यां नैव दृश्यते। भवद्भिरपि दृष्टचरमिदं स्यादिति अहं मन्ये। अस्तु, अत्र एतावदेव प्रतिपादनीयमस्ति। प्रातिपदिकार्थ लिंग परिमाण वचनानि एव इति विग्रहवाक्यं, प्रातिपदिकार्थ लिंग परिमाण वचन मात्रम् इति सामासिकं पदम्, एतावता अश्वपद विग्रहः अयञ्च नित्य समासः तत्पुरुषः इति वक्तुं शक्यते। अतः एतावत् पर्यन्तं प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे इति पदे कः समासः, कीदृशः विग्रहः इत्यादिकं प्रतिपादितम्। यद्यपि मनोरमा कृता भट्टोजीदीक्षितेन विग्रह स्वरूपं यत् प्रतिपादितं तद् विग्रह स्वरूपं नास्ति। तत्र प्रातिपदिकार्थादीनि एवं रूपेण संक्षेपतः तैर्लिखितं। वस्तुतः विग्रहवाक्यम् एवं रूपेण भवद्भिः प्रतिपादनीयम्। अन्यथा तानि एव इति विग्रहवाक्यं यदा भवति तदा तन्मात्रमिति रूपं स्यात्। किन्तु तस्य दीक्षितस्य अयमभिप्रायः तानि इत्यनेन प्रातिपदिकार्थ लिंग परिमाण वचनानि एतावत्पर्यन्तं ग्राह्यम्। अभिप्रायः वस्तु स्थितिर्नास्ति, यतोहि यादृशं समासस्वरूपं तादृशमेव विग्रहवाक्यम् अस्माभिः वक्तव्यं भवति। भवेन्नाम तावत्पर्यन्तम् उच्यते चेत् ग्रन्थस्य विस्तारः भवति। एतावता भट्टोजीदीक्षितेन तथाविधम् उक्तं वर्तते। इदानीम् अग्रे सरामः। अत्र केचन विषयाः अवश्यं ध्येयाः सन्ति। अत्र किं भवति, एकः न्यायः भवद्भिः सर्वैः श्रूयते। द्वन्द्वादौ द्वन्द्वमध्ये द्वन्द्वान्ते च स्तूयमाणं पदं प्रत्येकम् अभिसंबध्यते। अनेन न्यायेन अनया परिभाषया मात्रे इति पदस्य द्वन्द्वघटकैः प्रत्येकं पदैः साकम् अन्वयः विधीयते। एवञ्च प्रातिपदिकार्थ मात्रे, लिंग मात्रे, परिमाण मात्रे, वचन मात्रे इमानि चत्वारि वाक्यानि जायन्ते। अतएव चतुर्णां वाक्यानां पृथक्तया उदाहरणानि कौमुद्यां दत्तानि सन्ति, भवद्भिः सर्वैः श्रुतानि ज्ञातानि। इदानीम् अत्र महान्तः एके वैयाकरणाः आसन्, आचार्याः रामप्रसाद त्रिपाठिवर्याः। तैः किञ्चिदुक्तमासीत्, अस्माभिः सन्देहः कृतः, तं विषयम् अहं प्रतिपादयामि। भवद्भिः सर्वैर्ज्ञायते अन्वयस्तावत् पदानां न भवति, अर्थयोः परस्परम् अन्वयः सम्बन्धः। शब्द यथा राज्ञः पुरुषः इति वाक्यं वर्तते। अत्र राजपदस्य पुरुषपदे स्वस्वामी भाव संबंधेन अन्वयः न भवति। नैव तत्र राजपदं स्वामी पुरुषपदं वा सेवकः इति नास्ति, अपितु राजपदार्थः पुरुषपदार्थे स्वस्वामी भाव संबंधेन अन्वेति इति ज्ञायतेव।
किंतु शब्देपि सब व्यवहारः भवति शब्दार्थयोस्तादात्म्यात् इति नियमेन। अयं कश्चन अतिरिक्तः विषयः नास्ति। मया शंकितं मात्र शब्दस्य प्रत्येकं योगः कथं, शब्दार्थस्य योगः भवति न तु शब्दस्य। तदा तैः झटीति प्रोक्तमासीत् तस्मिन् काले अयं विषयः क्वापि न लिखितः। मात्रं शब्दः इति क्रमधारयः नास्ति, अपितु मात्रं शब्दः यस्य सः मात्र शब्दः तस्य प्रत्येकम् अन्वयः। तदा पश्यतु, मात्रं शब्दः यस्य षष्ठ्यर्थे बहुव्रीहि, षष्ठ्यर्थस्तावत् वाच्यवाचक भाव संबंधः। यथा पीतांबरः इत्यत्र पीतम अंबरम यस्य, तत्र पीत पदार्थः अंबर पदार्थे अभेदेन अन्वेति। पुनः अग्रे तत्र संबंधः षष्ठ्यर्थः संबंधः प्रतीयते। एवंच अर्थः भवति पीता भिन्न अंबर संबंधी पुरुषः। तदवत् मात्रं शब्दः यस्य, अत्रापि षष्ठ्यर्थे बहुव्रीहि, षष्ठ्यर्थस्तावत् संबंधः सच संबंधः वाच्यवाचक भावः। एवंच मात्र पदार्थः अभेद संबंधेन शब्दे अन्वेति, शब्दस्य पुनः वाच्यवाचक भाव संबंधेन अर्थे अन्वयः। एवंच मात्रं मात्र शब्दः इत्यस्य वाच्यार्थः भवति मात्रा भिन्न शब्द संबंधिनः अर्थस्य संबंधश्च वाच्यवाचक भाव रूपः। अर्थात मात्र रूपः यह शब्दः तस्य वाच्यस्य अर्थस्य प्रत्येकम् अन्वयः। प्रत्येकं नाम द्वंद्व घटक प्रत्येक पदार्थै साकम् अन्वयः। अन्वयस्य रीतिः कठिना वर्तते। सा रीतिः तत्र टिप्पण्यां मात्र पदार्थः कः, कथञ्च अन्वयः, स विषयः सर्वान्ते उच्यते परिष्कार कथनावसरे। किन्तु अत्र नैव भ्रमितव्यं, केवलं शब्दार्थयोस्तादात्म्यमिति कृत्वा शब्दस्य शब्देन साकम् अन्वय व्यवहारः दीक्षितेन कृतः इति न, अपितु तत्र गुरुभिः एवमपि अत्र अर्थः प्रतिपादितः मन्येऽहं क्वापि टीका ग्रन्थे ईदृशी व्याख्या अस्याः पंक्तेः नास्ति। अस्तु, इदानीं मात्र शब्दस्य प्रत्येकम् अन्वयः वस्तुतः इयमिति रीतिः सम्यक् नास्ति। किमस्ति, एकः विषयः भवन्तः सर्वेपि विद्वांसः, राज्ञः पुरुषः इत्यत्र राजपदार्थस्य पुरुषपदार्थे अन्वयः भवति इति व्यवहारः अस्ति। पुरुषपदार्थस्य राजपदार्थे अन्वयः इति तु आर्थिकः व्यवहारः, तथा व्यवहारः अस्माभिः न दृश्यते। प्रकृतेपि आर्थिकः व्यवहारः वस्तुतः किं भवति, द्वंद्व घटकानि यावन्ति पदानि तैः पदैः उपस्थापिताः ये ये अर्थाः तेषाम् अर्थानां मात्र पदार्थे अन्वयः भवति। यैस्तावत् परिष्कारः अधीतः ते सम्यक् जानन्ति। मात्र पदार्थस्य अत्र अन्वयः नास्ति, अपितु एतेषां मात्र पदार्थे अन्वयः। किन्तु यदि एतेषां मात्र पदार्थे अन्वयः, तदा मात्र पदार्थस्यापि एषु अन्वयः वर्तते एव इति कृत्वा तत्र कौमुद्याम् अन्यत्रापि टीकाग्रन्थे व्याख्याने सर्वत्र अस्माभिः पाठ्यते मात्र शब्दस्य प्रत्येकम् अन्वयः। वस्तुतः अस्य ग्रन्थस्य एवं व्याख्यानं कार्यं सर्वत्रैव द्वंद्व घटकानां प्रत्येकं द्वन्द्वान्ते सूर्यमाणे पदे अन्वयः भवति। अतः प्रकृते तत्र द्वन्द्वसंज्ञकः वर्तते प्रातिपदिकार्थ लिंग परिमाण वचन शब्दः।
तद घटकानि पदानि प्रत्येकं कानि कानि सन्ति तदा प्रातिपदिकार्थ इति लिंग इति परिमाण इति वचन इति इत्येतेषाम् अथवा एतेषां ये अर्थाः सन्ति तेषाम् अर्थानां मात्र पदार्थे अन्वयः भवति। अतः अनया परिभाषया मात्र शब्दस्य प्रत्येकं योगः क्रियते। अत्र आदेः उदाहरणं भवद्भिः ज्ञायते एव। बहूनि उदाहरणानि सन्ति। तुल्यास्य प्रयत्नं सवर्णम् अधिसिंहस्थासाङ्करम् इत्यादिषु सर्वत्रैव आदिभूतं यत् पदं तस्य पदस्य प्रत्येकमन्वयः। मध्यस्य उदाहरणं भवादि प्रकरणे वार्तिके अस्माभिः अवाप्यते। अन्तः शब्दस्याङ्की विधि णत्वेषु उपसर्गत्वं वाच्यम्। अंकी विधि णत्वेषु अत्र मध्ये पतितः विधि शब्दस्य त्रिषु अन्वयः। एवञ्च अंग विधौ की विधौ णत्व विधौ अन्तः शब्दस्य उपसर्गत्वं भवतीति वार्तिकार्थः जायते। मध्यस्य उदाहरणानि अल्पानि सन्ति, किन्तु गीतायां क्वचित् क्वचित् एतस्य उदाहरणानि अवाप्यन्ते। अस्माभिः कदाचित् उक्तमासीत् क्वचित् कथम् एवम् अन्वयः एकत्र एव दृश्यते। तदा अस्माकं गुरुचरणैः मणिद्राविडवर्यैः अनेकानि उदाहरणानि गीतायां प्रदर्शितानि। किन्तु अत्र एकः विषयः आयाति। कः विषयः? अत्र परिभाषायां त्रीणि वाक्यानि सन्ति। द्वन्द्वादौ, द्वन्द्वमध्ये, द्वन्द्वान्ते च। आदिपदः आदिपदं यदि आद्यवयव परं, मध्यपदं मध्यावयव परं, अंतपदं अन्तावयव परं, तदा संगतिर्नास्ति। तदा अर्थः भवति द्वन्द्वस्य यः अन्तावयवः तस्य प्रत्येकमन्वयः। मात्रपदं तु द्वन्द्व समासस्य द्वन्द्वसंज्ञकस्य पदस्य अन्तावयवः नास्ति। यतोहि तत्र द्वन्द्वः तावत् केवलं प्रातिपदिकार्थ लिंग परिमाण वचन इत्येतावत् पर्यन्तं। तत्र अन्तत्वं वचन शब्दे न तु मात्र शब्दे। अतः अत्र कल्पना क्रियते अंत शब्दः पर समीप परः। परः अन्तः यः अवयवः तस्य समीपे सूर्यमाणं पदं प्रत्येकम् अभिसंबध्यते। अतः अस्य वचनस्य एवं संगतिः वक्तव्या। द्वन्द्व संज्ञकः यः शब्दः यथा प्रातिपदिकार्थ लिंग परिमाण वचन एतावत् पर्यन्तं, तस्य यः अन्तावयवः परावयवः वचन शब्दः तत्समीपं पदं मात्रपदं तस्य प्रत्येकमन्वयः। एवमेव आदि शब्दस्य आदि समीपम् इत्यर्थः। एवं प्रकारेण एतस्य व्याख्यानं करणीयम्। अत्र लक्ष्मी टीका कृता अन्यैरपि बहुभिः व्याख्याकर्तृभिः प्रोक्तमासीत् यत् एतस्य एतावत् वचनस्य आवश्यकता नास्ति। एतावन् मात्रमुच्यतां द्वन्द्वान्ते सूर्यमाणं पदं प्रत्येकम् अभिसंबध्यते। अंत शब्दः समीपवाची। सामीप्यं तावत् द्विविधं भवति, पूर्वकृतं परकृतं। तुल्यास्य प्रयत्नं सवर्णम् इत्यत्र पूर्वकृतं सामीप्यं, प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे इत्यत्र परकृतं सामीप्यम्। एतावता द्वन्द्वान्ते सूर्यमाणं पदं प्रत्येकम् अभिसंबध्यते। एतावद् मात्रमुच्यताम्, अन्येषाम् आवश्यकता नास्ति इति प्रोक्तं बहुभिः विद्वद्भिः। किन्तु चिन्ता भवति, अस्तु इदानीं द्वन्द्वान्ते स्तूयमाणं पदम् एतावन् मात्रं यदि उच्यते अस्माभिः, तदा अन्तः शब्दस्याङ्की विधिरत्वे सुपसर्गत्वं वाच्यम् इत्यत्र का गतिः? मध्यस्य अत्र चर्चा इव नास्ति।
तदा अस्माभिः कल्पना कृता, यद्यपि लिखितं नास्ति क्वचित्, अत्र आवश्यकता नास्ति, अत्र एवं समासः क्रियताम्, अंच की विधिश्च णत्वञ्च इति अंकी विधिड़त्वानि तेषु अंकी विधिड़त्वेषु विग्रह एवं प्रदर्श्यते कर्तव्ये इति पदस्य अध्यारः क्रियताम् एवञ्च अङि कर्तव्ये कि विधौ कर्तव्ये णत्वे च कर्तव्ये उपसर्गत्वं वाच्यम् अर्थस्य संगतिरपि अस्ति। एतावता मध्यस्य आवश्यकता नास्ति, किन्तु एका चिन्ता भवति, विधि शब्द प्रयोगः तदानीं निरर्थकः। अंकीड़त्वानि तेषु अंकीड़त्वेषु एतावन् मात्रं पर्याप्तं भवति। अतः अयं तावत् शोध विषयः भवद्भिः सर्वैः सुधीभिः भवद्भिरपि विचारणीयम्। किञ्च एकः अन्योपि विषयः समायाते। विधि शब्दः मध्ये कथं पतितः? गीतायां यत्र यत्र उदाहरणानि गुरुभिः दत्तानि तत्रापि मया उक्तं, मध्ये पातः कथं तस्य शब्दस्य केन नियमेन? अयमपि नियमः भवद्भिः सर्वैः विचारणीयम्। किन्तु लक्ष्मी टीका कृता, अन्ते इदमेव प्रोक्तं, द्वन्द्वान्ते स्तूयमाणं पदं प्रत्येकम् अभिसंबध्यते, एतावन् मात्रं पर्याप्तम्। अंतशब्दः समीपवाची, सामीप्यञ्च पूर्वकृतं परकृतं वा गृह्यताम्, सर्वत्र निर्वाहः भवति। एतावतः दीर्घभूतस्य वचनस्य आवश्यकता नास्ति। पुनः एकः विषयः, यदा वयं छात्राः तस्मिन् काले शास्त्रार्थ प्रतियोगितायां विषयः आगतः, भो इदं वचनं कीदृशं वचनं? तदा सर्वैः वक्तुं शक्यते परिभाषा वचनं। प्रायेण परिभाषा विषये भ्रान्तिरस्ति छात्राणां। परिभाषानां भगवता पाणिनिना सूत्ररूपेण यावन्ति परिभाषा वचनानि प्रोक्तानि तावत्याः परिभाषाः, अथवा परिभाषेन्दुशेखरे याः परिभाषाः प्रोक्ता नागेशेन ताः एव परिभाषाः सन्ति, एवं न। यत्र क्वचिदपि भगवता पाणिनिना कंठरवेण नोक्तं, किन्तु ज्ञापकेन युक्तया न्यायेन वा सिद्धं यद्यद् वचनं तत्सर्वमपि वचनं परिभाषा वचनम् इति वक्तुं शक्यते। अतः इदमपि वचनं परिभाषा वचनं भवेन्नाम परिभाषा। किन्तु पाणिनिना अनुच्चरिताः परिभाषाः ताः एव प्रमाणभूताः, यासु परिभाषासु किंचित् ज्ञापकं, काचिद् युक्तिः, कश्चन न्यायः यदा अस्माभिः प्रदीयते, अस्यां परिभाषायां का तावत् युक्तिः? तदा एकः टीकाग्रन्थः बहु प्राग् अस्माकं पार्श्वे आसीत्, इदानीमपि पण्डितानां पार्श्वे गृहे क्वचित् क्वचिदस्ति। कौमुदी कल्पलतिका व्याख्याविशेषः, कौमुद्याः व्याख्याविशेषः। तस्यां व्याख्यायां टीकाकर्त्रा इमां शङ्काम् उत्थाप्य समाधानमपि दत्तं। किं समाधानं? मदीयं किञ्चित् नास्ति, तेन यदुक्तं तदेव अहम् इदानीं वदामि। तैरुक्तम्, अयं न्यायः सह विवक्षामूलः, सह विवक्षामूलैसा परिभाषा इति वचनं यावदहं स्मरामि तत्र वर्तते। अर्थात् यदि इयं परिभाषा नाङ्गीक्रियते तदा सह विवक्षा न भवति। सह विवक्षा नास्ति तदा द्वन्द्वस्य प्रवृत्तिरेव नास्ति। तत्र सह विवक्षानां द्वन्द्वघटकानां पदार्थानां एकस्मिन् पदार्थे यदा अन्वयः तदा एव सह विवक्षा। पश्यतु, परिष्कारे तु उच्यते एव एकधर्मावच्छिन्नस्य एकधर्मावच्छिन्नसंसर्गेण एकधर्मावच्छिन्ने अन्वयः, एवं रूपेण अस्माभिः तत्र सह विवक्षा तत्र तत्र प्रोक्ता वर्तते। अस्य सामान्य भाषया यदि उच्यते, यथा धव खदिरौ छिन्धि, धव खदिर समुदायस्य कर्मता संबंधेन छेदने यदा एकत्र अन्वयः
तदा सह विवक्षा द्वन्द्वस्य प्रवृत्तिः भवति। प्रकृतेपि पश्यतु, प्रातिपदिकार्थस्य लिङ्गञ्च परिमाणञ्च वचनञ्च इत्यत्र तथाविधः द्वन्द्वसमासः अत्र वक्तव्यः। यदि सन्निहितत्वात् उपस्थितत्वात् वचन पदार्थस्य केवलस्य मात्र पदार्थे अन्वयः क्रियते, अन्येषां पदार्थानां यदि मात्र पदार्थे अन्वयः नास्ति, तदा द्वन्द्वघटक पदार्थानां सर्वेषाम् एकत्र अन्वयाभावेन सह विवक्षा न सिद्ध्यति। सह विवक्षायाः अभावे तत्र द्वन्द्वस्य प्राप्तिरेन्न भवति। अतः सूत्रकारस्य ते निर्देशाः असङ्गताः भवन्ति। एतावता अगत्या सह विवक्षा सम्पादनाय अस्माभिः अयं न्यायः अङ्गीक्रियते यत् द्वन्द्वघटक पदार्थानां सर्वेषाम् एकत्रैव एकस्मिन्नेव पदार्थे अन्वयः अस्माभिः अंगीकार्यः। अस्तु, इदानीम् इदं सिद्ध्यति अन्ते छात्राणां कृते मात्र पदार्थस्य द्वन्द्वघटक प्रत्येक पदार्थैः साकम् अन्वयः। कथम् अन्वयः? द्वन्द्वादौ इति परिभाषया अन्वयः। अस्यां परिभाषायां मानं सह विवक्षा, युक्तिः सह विवक्षा। एवञ्च अत्र प्रातिपदिकार्थमात्रे, लिङ्गमात्रे, परिमाणमात्रे, वचनमात्रे च प्रथमा एवं प्रकारेण चत्वारि वाक्यानि अत्र भवन्ति। इदानीम् अस्माभिः क्रमेण चतुर्णां वाक्यानाम् अर्थनिरूपणम्, उदाहरणानि, प्रत्युदाहरणानि यथाक्रमं यथा कौमुद्याम् उदाहरणानि प्रदर्शितानि तेनैव क्रमेण चत्वारि वाक्यानि तेषाम् उदाहरणानि प्रोच्यन्ते। सर्वादौ आगच्छति प्रातिपदिकार्थ मात्रे प्रथमा। अत्र एकः विषयः अवश्यम् अस्माभिः वक्तव्यः। अस्माकम् अनुभवः अस्य सूत्रस्य प्रक्रियादृष्ट्या तथा महत्त्वं नास्ति। मया बहु शोधकार्यं कृतम् अस्य सूत्रस्य विषये, किन्तु बोधदृष्ट्या, व्युत्पत्तिदृष्ट्या अत्यन्तमेव महत्त्वम्। अन्यथा अभीते प्रथमा इति लघुभूतं वचनमेव पर्याप्तम्। अस्य वचनस्य व्युत्पत्तिदृष्ट्या महत्त्वमस्ति। अतएव छात्राणां पठनकाले अस्माभिरपि किञ्चित् काठिन्यम् अनुभूतं, किन्तु मन्येऽहम् एकम् इदं सूत्रम् आयाति तदा तादृशम् अस्माकं चक्षुः भवति येन चक्षुषा अस्माभिः शास्त्रं सम्यक् पठितुं शक्यते, दृष्टिः काचिदागच्छति। अस्तु, इदानीं प्रातिपदिकार्थ मात्रे प्रथमा, अर्थात् प्रथमा विभक्त्या प्रातिपदिकार्थस्य बोधः। प्रातिपदिकार्थ मात्रं बोधनीयं चेत् प्रथमा विभक्तिर्भवति। कस्मात् भवति इति ज्ञानम् अत्र सूत्रे नास्ति। एवं वक्तुं शक्यते प्रातिपदिकाद् भवति, किन्तु प्रातिपदिकाधिकारे इदं सूत्रं नास्ति। वस्तुतः प्रातिपदिकम् अधिकृत्य स्वौजस्मौडिति सूत्रेण विहिता या प्रथमा, तस्याः प्रथमायाः प्रातिपदिकार्थ मात्रम् अर्थः इति वक्ति इदं सूत्रम्। अथवा नियम्य विधानम् इति पक्षे प्रथमा भवति इत्यपि वक्तुं शक्यते। सर्वथा असंगतिर्न, यद्यपि नियम सूत्रम् अर्थबोधकं सूत्रम्, किन्तु पृथक्तया अस्य बोधो नास्ति। स्वौजस्मौडिति सूत्रेण एकवाक्यतां विधाय प्रथमा
अनेनापि विधीयते इति वचने कश्चन दोषोऽपि नास्ति, किन्तु सामान्यतः प्रसिद्धिः इयमेव वर्तते यत् विहिता प्रथमा तेन सूत्रेण विहितायाः प्रथमायाः प्रातिपदिकार्थ मात्रम् अर्थः अनेन सूत्रेण प्रतिपाद्यते तथैव अस्माभिः ज्ञायते। किन्तु छात्राणां कृते विधि सूत्रमिति मत्वा अर्थवर्णनं यदा क्रियते तेषां कृते किञ्चित् सौकर्यं भवति। प्रातिपदिकार्थे प्रातिपदिकार्थ मात्रे प्रथमा अनेन क्रियते, किन्तु भो यावत् पर्यन्तं प्रातिपदिकार्थ शब्दस्य कः अर्थः मात्र शब्दस्य कः अर्थः अस्माभिः न ज्ञायते तावत् पर्यन्तं प्रातिपदिकार्थ मात्रे प्रथमा अस्माभिः वक्तुं न शक्यते। अतः प्रातिपदिकार्थः कः, प्रातिपदिकार्थः कः इत्यस्य प्रकृते अभिप्रायः प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इति सूत्र घटकीभूतं प्रातिपदिकार्थ इति पदं तेन पदेन कस्य कस्य अर्थस्य ग्रहणम् इति निश्चयः आवश्यकः। ईदृश निश्चयानन्तरमेव अस्माभिः प्रातिपदिकार्थे प्रथमा इति ज्ञातुं शक्यते। तदा एवं वक्तुं शक्यते भो अत्र किं काठिन्यं, प्रातिपदिकार्थ शब्दस्य व्युत्पत्तिः पूर्वम् अस्माभिः प्रदर्शिता, तया व्युत्पत्त्या यः अर्थः आगच्छति स एव अर्थः गृह्यताम्। तदा का व्युत्पत्तिः, भवद्भिः सा व्युत्पत्तिः श्रुता गत्तिने प्रातिपदिकनिष्ठ शक्ति विषयी भूतो अर्थः प्रातिपदिकार्थः इति व्युत्पत्ति अस्माभिः तत्र उक्ता। व्युत्पत्त्या अयमेव अर्थः लभ्यते। सामान्य भाषया उच्यते चेत् प्रातिपदिके काचित् शक्तिरस्ति सर्वेषु प्रातिपदिकेषु। यथा राम इति प्रातिपदिकं गृह्यताम्, राम प्रातिपदिके एका शक्तिः वर्तते, सा शक्तिः अर्थं बोधयति, अर्थम् उपस्थापयति। कथं ज्ञातुं शक्यते राम शब्दे काचित् शक्तिः, तया शक्त्या कः कः अर्थः उपस्थाप्यते इति ज्ञानं तु अन्वय व्यतिरेकाभ्यां भवति। राम शब्दोच्चारणानन्तरं राम शब्द श्रवणानन्तरं ये अर्थाः प्रतीयन्ते तएव अर्थाः राम प्रातिपदिकनिष्ठ शक्ति विषयाः, राम प्रातिपदिकार्थाः। प्रकृते एकस्य प्रातिपदिकस्य कृते केवलं व्याख्यानं नास्ति, सर्वेषां प्रातिपदिकानां ग्रहणम् अत्र विवक्षितम्। अतः सामान्येन उक्तं प्रातिपदिकार्थ मात्रे प्रथमा। प्रातिपदिकार्थः प्रातिपदिकनिष्ठ शक्ति विषयी भूतो अर्थः, प्रातिपदिकनिष्ठ शक्ति विषयाः अर्थाः। तदा पुनः प्रश्नः भवति भो प्रातिपदिकनिष्ठ शक्ति विषयाः अर्थाः के के? तदा अनुभवः एव प्रमाणं। केनापि वक्त्रा रामः इति उक्तम्, अस्माभिः श्रोतृभिः रामः इति श्रुतं। रामपदश्रवणानन्तरम् अस्माकं बुद्धिर्भवति कश्चन रामः वर्तते, किञ्चित् द्रव्यभूतमस्ति व्यक्तिविशेषः। पुनः किमस्ति तत्र रामत्वं कश्चन धर्मः। स्वतः एव सर्वेषां प्रतीतिर्भवति। केवलम् इयान् भेदः सामान्यजनः श्रुत्वा वर्णनं कर्तुं न पारयति, किन्तु बोधस्तु सर्वेषां समानः भवति। रामः इति पदश्रवणानन्तरं यथा वैयाकरणस्य रामस्य रामत्वस्य पुंस्त्वस्य एकत्वस्य कर्तृत्वस्य इत्येतेषां पञ्चानाम् अर्थानाम् अवबोधः, तथैव हालिकस्यापि ते पञ्च अर्थाः अवबुध्यन्ते। इयान् भेदः भवति अस्माभिः
वैयाकरणैः के अर्थाः अवबुध्यन्ते निरूपणं कर्तुं शक्यते तैः निरूपणं न क्रियते। बोधस्य कृते व्याकरण ज्ञानं नैव आवश्यकम्। अतएव भगवान भाष्यकारः भगवान पतंजलिः वदति शास्त्रे कृत प्रयत्नाः अप्रवीणाः अकृत प्रयत्नाश्च प्रवीणाः तत्र शक्तिग्रहः व्यवहारेण मुख्यतः भवति। अस्तु, इदानीं रामपद श्रवणानन्तरं घटपद श्रवणानन्तरं मठ प्रातिपदिक श्रवणानन्तरं सर्वेषां पंच अर्थाः अवबुध्यन्ते। अतएव पंचकं प्रातिपदिकार्थः इति प्रसिद्धिः। कारिका पिकाचिदुक्ता वर्तते, सर्वत्र लिखिता वर्तते, किंतु मूलं क्व अस्माभिः न ज्ञायते। भवद्भिः ज्ञायते चेत् फेसबुक द्वारा लिखित्वा अवश्यं प्रेषणीयं। तत्समानार्थकं वाक्यं भूषणे अस्ति, किंतु काश्यां यद् वाक्यं या कारिका वाप्यते स्वार्थो द्रव्यंच लिंगंच संख्याकारकमेव च अमी पंचैव नामार्थाः त्रयः केषाञ्चिदग्रिमाः। एतदर्थकं वाक्यं तु बहुत्र अस्ति, किन्तु इयं कारिका ईदृशं वाक्यं कस्यां टीकायां मूले वर्तते अन्वेषणस्य विषयः। किन्तु परंपरायां बहुकालात् इयं कारिका अस्माभिः श्रूयते, गुरुभिः पाठिता, अस्माभिः पठिता इयं कारिका। अस्तु, तर्हि प्रातिपदिकार्थ शब्दस्य या व्युत्पत्तिः तया व्युत्पत्त्या पंचकं प्रातिपदिकार्थः इति फलति। पंचकं नाम क्रमेण स्वार्थः। स्वार्थः इत्यस्य व्याख्यानं जातिः इति प्रायेण उक्तमस्ति, किन्तु तत्र जातिमात्रं न विवक्षितम्। स्वार्थः प्रवृत्तिनिमित्तं, तच्च प्रवृत्तिनिमित्तं क्वचित् जातिरूपं, क्वचिद् उपाधिरूपं, क्वचिद् सम्बन्धरूपं, क्वचिद् लिङ्गरूपं, क्वचित् क्रियारूपं विविधं भवितुमर्हति। सामान्येन उच्यते चेत् प्रकारीभूतः धर्मः, किन्तु सर्वथा एवं वक्तुं न शक्यते। घट इति उच्यमाने प्रकारीभूतौ द्वौ धर्मौ वर्तेते, घटत्वं पुंस्त्वम् एकत्वमपि प्रकारः, किन्तु सर्वेपि प्रकाराः स्वार्थभूता इति न। तस्य लक्षणं प्रवृत्तिनिमित्तस्य लक्षणं टीकायां प्रदत्तमस्ति, अग्रे मयापि प्रोच्यते, तस्मिन् अवसरे अस्माभिः उच्यते। किन्तु सामान्येन स्वार्थः जातिरपि भवितुमर्हति, उपाधिरपि भवितुमर्हति, क्रियापि भवितुमर्हति, यथा भवद्भिः ज्ञायते। क्वचित् जातिरिति लिखितं, तत्र जातिरिति उपलक्षणम् अन्येषां प्रवृत्तिनिमित्तानाम्। अतः स्वार्थः प्रवृत्तिनिमित्तं। द्रव्यं व्यक्तिः धर्मी, यथा घटः पटः इत्यादि, तत्र द्रव्यं धर्मी। लिंगं ज्ञायतेव, स्त्रीत्वं पुंस्त्वं नपुंसकत्वं। प्राण स्त्रीत्वम् इति उच्यते चेत् भ्रमः भवति। लिंग विषये हिंदी भाषया प्रभाविताः एवं जानन्ति स्त्री इति लिंगं। वस्तुतः स्त्री इति लिंगं न। भाषायां तथा प्रयोगः संस्कृतेऽपि अस्ति, यथा स्त्रियाम् इति सूत्रे, किन्तु तत्र स्त्रियाम् इत्यस्य स्त्रीत्वम् इत्यर्थः। अतः लिंगं स्त्रियां भवति, न तु स्त्री एव लिंगं, पुरुषः एव लिंगम् इति न। तत्र पुंस्त्वं लिंगं चिह्नम्। एवञ्च स्वार्थः एकः प्रातिपदिकार्थः। अत्र किञ्चित् तथा भवति मध्ये मध्ये अस्माकं यंत्रविज्ञान। एवञ्च स्वार्थः प्रवृत्तिनिमित्तं, द्रव्यं व्यक्तिः, लिंगं स्त्रीत्वं पुंस्त्वं नपुंसकत्वं, संख्या भवद्भिः ज्ञायते एव, एकत्वं द्वित्वं बहुत्वं, कारकञ्च, कारकमपि ज्ञायते एव, षट् कारकाणि भवन्ति। एवञ्च पंच अर्थाः प्रातिपदिकार्थाः अन्वय व्यतिरेक बलेन अस्माभिः ज्ञायन्ते। तदा प्रश्नः भवति, प्रातिपदिकार्थे प्रथमा
प्रातिपदिक प्रातिपदिकार्थे प्रथमा इत्युच्यमाने अस्य अभिप्रायः भवति। पश्यन्तु, स्वार्थे प्रथमा, व्यक्तौ प्रथमा, लिंगे प्रथमा, संख्यायां प्रथमा, कारके च प्रथमा। एषु पंचसु अर्थेषु प्रथमा भवति कदा? यदा प्रातिपदिकार्थे प्रथमा इति उच्यते तदा। किम इदं ग्राह्यम अग्राह्यम वा इदानीं विचारणीयम्। अन्ते सामान्येन एवं उच्यते प्रातिपदिकार्थ शब्देन पंचकं प्रातिपदिकार्थः इति पक्षः यदा अंगीक्रियते तदा किम दूषणं, कः वा लाभः, पंचकं प्रातिपदिकार्थ इति धर्तुं शक्यते न वा इति विचारणा अत्र आयाति। तदा तत्र उच्यते सर्वैः, यद्यपि व्युत्पत्त्या प्रातिपदिकार्थ शब्देन पंचकं प्रातिपदिकार्थः इति लभ्यते, किन्तु व्युत्पत्तिलभ्यः स्वाभाविकः प्रातिपदिकार्थ शब्दार्थः अत्र सूत्रे धर्तुं न शक्यते। अत्र संदेहः न करणीयः। अत्र विचारः केवलम् एतस्मिन् सूत्रे यस्तावत् प्रातिपदिकार्थ शब्दः तस्य अर्थस्य विषये भवति। अन्यत्र क्वचित् प्रातिपदिकार्थ शब्दः प्रयुक्तः, तेन प्रातिपदिकार्थ शब्देन पंचकं ग्राह्यं चतुष्कं वा ग्राह्यं गृह्यतां, तत्र कश्चन विद्वेषः नास्ति। किन्तु अत्र सूत्रे प्रातिपदिकार्थ शब्देन पंचकं प्रातिपदिकार्थः धर्तुं न शक्यते। गृह्यते तदा सूत्रे भगवता पाणिनिना यल्लिङ्गग्रहणं कृतं यच्च वचनग्रहणं कृतं तयोः उभयोः वैयर्थ्यं समायाति। कथम्? अत्र प्रायेण अस्माभिः पाठ्यते कथं वैयर्थ्यम् इति छात्राणां बुद्धौ नैव आगच्छति। अत्र पश्यतु, प्रातिपदिकार्थ शब्देन अस्माभिः यदा पंच अर्थाः गृह्यन्ते तदा कथं तयोः वैयर्थ्यं? भोः पश्यतु, प्रातिपदिकार्थ मात्रे इत्युक्त्वा भगवता सूत्रे जाति व्यक्ति शब्दयोः उपादानं न कृतम्। एवं सूत्रं भगवता न निर्मितं प्रातिपदिकार्थ स्वार्थ व्यक्ति लिंग परिमाण वचन मात्रे प्रथमा इति सूत्रं पाणिनिना नैव निर्मितं। कुतः? स्वार्थस्य व्यक्तेश्च पृथग् उपादानस्य इदानीम् आवश्यकता नास्ति। यतः प्रातिपदिकार्थ शब्देनैव द्वयोः गतार्थता वर्तते। प्रातिपदिकार्थ इति उच्यमाने जातेरपि संग्रहः व्यक्तेरपि संग्रहः। अतएव पाणिनिना पृथक्तया सूत्रे व्यक्तिपदं स्वार्थपदं वा नैव निक्षिप्तम्। यतः प्रातिपदिकार्थेनैव तयोः गतार्थत्वं मत्वा तयोर उल्लेखः भगवता न कृतः। यदि पंचकं प्रातिपदिकार्थ इति पक्षः अंगीक्रियते तदा प्रातिपदिकार्थे यथा व्यक्तेः गतार्थता स्वार्थस्य गतार्थता तथैव लिंगस्यापि संख्यायाः अपि गतार्थत्वं भवति। उभयोः पृथक्तया उपादानं सूत्रकर्तुः अनावश्यकं स्यात्। एतावता अत्र पंचकं प्रातिपदिकार्थः इति धर्तुं न शक्यते। कश्चन भिन्नः पारिभाषिकः प्रातिपदिकार्थः प्रातिपदिकार्थ शब्देन अत्र सूत्रे ग्राह्यः। तत्रापि लिंग ग्रहणस्य चर्चा सर्वत्र भवति। वचन ग्रहणस्य चर्चा अस्मिन् प्रसंगे प्रायेण टीकाकर्त्रा न क्रियते। कथं न क्रियते तस्य कारणं वचनग्रहणस्य वैयर्थ्यं, किन्तु न्यायस्य अनित्यताम् उक्त्वा वचनग्रहणं सार्थकम् इति अग्रे उच्यते वक्ष्यते। किन्तु लिंगग्रहणस्य
कथमपि सार्थक्यं न भवति इति कृत्वा लिङ्गग्रहणस्य वैयर्थ्यं सर्वत्र प्रतिपाद्यते। यतः उक्तार्थानाम् अप्रयोगः इति न्यायः अनित्यः इत्यत्र प्रमाणं भूत्वा वचनग्रहणम् अन्ते सार्थकं भवति। किन्तु पंचकं प्रातिपदिकार्थ इति पक्षे लिङ्गग्रहणस्य सार्थक्यं नास्ति। न केवलं पंचकं प्रातिपदिकार्थ इति पक्षे चतुष्कं गृह्यतां, त्रिकं वा गृह्यतां, पक्षत्रयेपि लिङ्गग्रहणस्य वैयर्थ्यं वर्तते। एतावता लिङ्गग्रहणसामर्थ्यात् प्रातिपदिकार्थशब्देन स्वाभाविकः व्युत्पत्तिलभ्यः अभिधया लब्धः प्रातिपदिकार्थः पंचकं प्रातिपदिकार्थः इति अत्र धर्तुं न शक्यते। अतएव लिङ्गग्रहणसामर्थ्यात् नियतोपस्थितिकः प्रातिपदिकार्थः ग्राह्यः इति भट्टोजिदीक्षितेन कौमुद्याः वृत्तौ लिखितमस्ति। अत्रापि एकः भ्रमः बहुकालपर्यन्तम् अस्माकम् आसीत्। केवलम् अत्र अनुभवमपि क्वचित् क्वचित् अहं श्रावयामि। अत्र एका विचारणा जाता, लिङ्गग्रहणं ज्ञापकं चेत् ज्ञापकं तदेव वरं यस्य स्वांसे चारितार्थ्यं वचनसिद्धिः फलमन्यत्र त्रीणि यदा भवन्ति तदा एव ज्ञापकत्वं संगच्छते इति काचिद् वैयाकरणानां सरणिः। किन्तु भवतां कृते इदमेव मे निवेदनम्, अत्र तथाविधं ज्ञापकत्वं नास्ति। अत्र कीदृशं ज्ञापकत्वं वस्तुतः कुत्र वर्तते? अत्र पाणिनेः वक्तुः तात्पर्यग्राहकत्वं। सामान्यवाचकं पदं यदा विशेषे प्रवर्तते तदा लक्षणा इति व्यवहारः, तत्रापि लक्षणा व्यवहारः। क्वचित् मानव सामान्यस्य बोधः अपेक्षितः, किन्तु ब्राह्मण इति पदं प्रयुक्तम्, अथवा क्वचित् ब्राह्मण मात्रस्य बोधः अपेक्षितः, मानव इति पदं प्रयुक्तम्। तर्हि मानवे ब्राह्मणोऽपि अस्ति, किन्तु सविशेषः। सामान्यवाचकस्य पदस्य विशेषे यदा पर्यवसानं तदा लक्षणा भवति। लक्षणायां सर्वत्र तात्पर्यग्राहकं किञ्चित् अपेक्षते। प्रकृते पश्यतु, प्रातिपदिकार्थ शब्दः प्रयुक्तः वर्तते। इदं भवद्भिः सर्वैर्धेयम्। प्रातिपदिकार्थ शब्दस्यापि कश्चन अर्थः अवश्यं भवति। प्रातिपदिकार्थ शब्दस्य अभिधया पंचकं प्रातिपदिकार्थः इति लभ्यते। अभिधया अर्थात व्युत्पत्त्या प्रातिपदिकनिष्ठ शक्ति विषयीभूतः यः कश्चनपि अर्थः सः अर्थः प्रातिपदिकार्थ शब्देन ग्राह्यः। इयम् अभिधायाः तत्र प्रवृत्तिः। प्रकृते तथा न ग्राह्यम्, अपितु प्रातिपदिकेन नियमेन प्रतीयमाना ये अर्था तएव अर्थाः अत्र ग्राह्याः सन्ति, विशेषाः अर्थाः ग्राह्याः सन्ति। एवञ्च सामान्यवाचकस्य प्रातिपदिकार्थिति पदस्य नियतोपस्थितिके अर्थे लक्षणा वर्तते। लक्षणायां ज्ञापकं किं, तात्पर्यग्राहकं किं, सूत्रे उपातं लिङ्गपदम्। इदमेव अस्य ग्रन्थस्य तात्पर्यं मम भाति। अन्यथा यथा अन्यासां परिभाषाणां तत्र तत्र यानि ज्ञापकानि दत्तानि, तत्र तत्र एकं वचनं, तद्वत् तत्र वचनं नास्ति। नियतोपस्थितिकः प्रातिपदिकार्थः इति अपूर्वम् अतिरिक्तं वचनमिति न, अपितु प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इति सूत्रघटकीभूतं प्रातिपदिकार्थ शब्देन किं ग्राह्यं तस्य कः अर्थः तमेव अर्थम आभ्यां पदाभ्यां विवृणोति भट्टोजिदीक्षितः। मानं तत्र लिंगग्रहणं न तु अत्र नियतोपस्थितिकं
नियतोपस्थितिकः प्रातिपदिकार्थः इति अतिरिक्तं परिभाषारूपं वचनं तेन वचनेन कश्चन प्रयोगः अग्रे सिद्ध्यति पूर्वं वा सिद्ध्यति इति न, अपितु अत्र प्रातिपदिकार्थशब्देन तादृशः एव अर्थः सुनिश्चितः लक्षणया ग्राह्यः तत्र तात्पर्यग्राहकं तावत् लिङ्गग्रहणम्। अतः ज्ञापकं तदेव वरं यस्य स्वांसे चारितार्थ्यम् इत्यादिकम् अत्र नैव उद्भावनीयम्। ईदृशी शंका न करणीया। पुनः वचनस्य कुत्र सार्थक्यम् इत्यादिकम् अन्वेषणं तु अनर्थकमेव भाति। भवद्भिः स्वयमेव अत्र विचारणीयम्। एवञ्च अत्र प्रातिपदिकार्थशब्देन नियतोपस्थितिकः अर्थः गृह्यते तत्र प्रमाणं लिङ्गग्रहणम्। एवं करणे लिङ्गग्रहणस्य कथं सार्थक्यं, नियतोपस्थितिक शब्दस्य कः अर्थः, कथं वा व्युत्पत्तिः, इदं सर्वम् अस्माभिः अग्रिम